शंभवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपते नमः उग्राय च भीमाय च अग्रे वधाय च दूरे वधाय च नमः हन्त्रे च हनीयसे च नमो वृषभ्यो हरिकेशभ्यो नमस्काराय च तारकाय च नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्थित्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः पार्याय च लालाय च नमः षष्ट्याय च भृन्याय च नमः सिकत्याय च प्रवाह्याय च ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनाम् उर्वारुकमिव यो अप्सुयोषधेशो यो रुद्रा विश्वा भुवनानि विवेश तस्मै रुद्राय नमो अस्तु। अयं मे हसिव भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमायुत पाशा मृत्युर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। ओम प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकस्तेनानेनाप्यायस्व ओम नमो भगवते रुद्राय शंभवे मृत्युर्मे पाहि सदाशिवो आयुर्वर्धताम्। ओम शंच मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे सौमनश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृति च मे विश्वञ्च मे महच्च मे संविश्च मे न्यात्रञ्च मे च मे रसुश्च मे शिरञ्च मे लयश्च